अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुग्मव्यामोहरस्तेतराणि धनाय मेने अस्मद्गुरोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदा दुष्टेन वर्त्मना ब्रह्मसूत्रपदां तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये क्रमप्राप्तं पञ्चमम् इदं द्वितीये उभयलिंगपादे पंचमम् इदम् उभयलिंगाधिकरणम्। ब्रह्मणि उभयलिंगत्व समर्थनम् अस्मिन् अधिकरणे क्रियते। अखिल कल्याण गुणाकरत्वं समस्त हेय प्रत्यनीकत्वम् इति इदं लिंगद्वयं परमपुरुषस्य। अयं परमपुरुषः इति अवगन्तुं विद्यमानः हेतुविशेषः कः इति चेत् इदं द्वयम् उभयं शङ्खचक्रवत् परमपुरुषस्य कृते अयं परमपुरुषः इति अवधारयितुमिव विद्यमानः अनितरसाधारणः गुणविशेषः, न अन्यत्र कुत्रापि विद्यमानः, केवलं परमपुरुषे एव विद्यमानः अयं हेतुविशेषः। अतः परमपुरुषस्य इदं स्वरूपं निरूपयति। अतः स्वरूप निरूपक धर्मत्वेन रूपेण इदं लिंगद्वयम्। एतद् हेतुरूपेण दृश्यते चेत् तदानीम् अयं परमपुरुषः एव इति निर्धारयितुं शक्यते। यथा धूमरूपेण हेतुना वह्निः निश्चीयते, तथा लिंगद्वयेन अनेन हेतुद्वयेन अनेन अखिल हेय प्रत्यनीकत्वं समस्त कल्याण गुणाकरत्वम् इत्याकारकेण अनेन लिंगद्वयेन अयं परमपुरुष एव इति निश्चेतुं शक्यते। अतः निर्णायकत्वादेव इदं लिंगं भवति। एवं तत्तादृश लिंगद्वयं परमपुरुषस्य ब्रह्मणि परे ब्रह्मणि यद्यपि तस्मिन् सर्वव्यापकत्वरूप धर्मविशेषः विभुत्वरूपधर्मविशेषः अस्त्येव, तत्तादृशे परमपुरुषे इदं लिंगद्वयम् अनितरसाधारणरूपम्। यतोहि विभुत्वम् आकाशेऽपि समायाति, परन्तु इदं लिंगद्वयं तादृशे विभुस्वरूपे परमपुरुषे इदम् अनितरसाधारणरूपेण विद्यमानं लिंगद्वयम् इति श्रुत्युक्तक्रमेण इव साधयति। अतः निर्विशेषं ब्रह्म इत्युच्यते चेत् तदानीं लिंगद्वयराहित्यमायाति। लिंगद्वयराहित्यमायाति चेत् सः परमपुरुष एव न। अतः परमपुरुषस्य साधकत्वेन रूपेण विद्यमानम् इदं लिंगद्वयं तस्य विशेषणरूपेण भवति। अतः इदं विशेषणद्वयं तदीयं स्वरूपं निरूपयति। अतः सार्वकालिकं सर्वदा विद्यमानम्। अतः तस्मिन्
निर्विशेषत्वं कथमपि साधितं न भवत्येव इत्येतदपि अर्थात् अनेन उपपादितं भवति। अतः तदादौ न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि इत्यनेन संशयम् उद्घाट्य अनन्तरं तत्र पूर्वपक्षिणाम् अभिप्रायञ्च विस्तारयति। किं जीवस्यैव तदन्तर्यामिणः परस्य ब्रह्मणोऽपि जागरस्थानप्रयुक्तदोषाः सम्भवन्ति उत न इति संशयः। परमपुरुषः एतस्मिन् पाञ्चभौतिके शरीरे अन्तर्यामिरूपेण वर्तते। अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इत्याद्युक्तरीत्या यथा जीवः अत्र अस्ति तथा परमपुरुषोऽपि वर्तते। अयं जीवः भिन्न भिन्न अवस्थां प्राप्नोति। जाग्रदवस्थायां जागृतो भवति, स्वप्नावस्थायां स्वप्नं पश्यति, सुषुप्त्यवस्थायां परमपुरुषे लीनो भवति, पुनर्जाग्रदवस्थायाम् उत्थितो भवति। एवञ्च जाग्रत् स्वप्न सुषुप्त्यादि अवस्थान्तरसम्बन्धेन एतस्मिन् जीवे दोषाः भवन्ति। नाम ज्ञानं संकुचितं भवति, विकसितं भवति, पुनर्संकुचितं भवति, भ्रान्तं भवति, विशिष्टं भवति, पुनर्विस्तृतं भवति। एवं रूपेण तस्य स्वरूपे एव संकोचविकासादिकं भवतीव भाति। यद्यपि स्वरूपे नास्ति, परन्तु एतस्य जीवस्य संकोचविकासादयः दोषाः भवन्ति। यदि जीवेन सह परमपुरुषः अपि अस्मिन्नेव शरीरे वर्तते, जीवोऽपि अस्ति, एवञ्च यथा जीवः संकोचविकासादिकं प्राप्नोति अवस्थान्तरसम्बन्धेन, तथा परमपुरुषस्यापि सहैव अस्मिन्नेव देहे द्वौ इमौ पक्षिणौ इव सुपक्षौ तिष्ठतः इत्येवं रूपेण द्वासुपर्णा सयुजा सखायौ इत्यादिना प्रतिपादितं खलु, तद्वत् अत्र परमपुरुषः अपि अस्ति। अतः जीवस्य अन्तर्यामिरूपेण विद्यमानस्य परमपुरुषस्यापि जाग्रदादि अवस्थासम्बन्धदोषाः सम्भवन्ति उत न इति संशयः। एतत् सम्भवन्ति इति वक्तव्यं भवति। किमर्थमिति चेत् श्रुतिर्वक्ति यः पृथिव्यां तिष्ठन् पृथिव्यान्तरः, य आत्मनि तिष्ठन् आत्मनोऽन्तरः, यम् आत्मा न वेद यश्चक्षुषि तिष्ठन् चक्षुषोऽन्तरः, यं चक्षुः न वेद यः श्रोत्रे तिष्ठन् श्रोत्रान्तरः, यं श्रोत्रं न वेद यो विज्ञाने तिष्ठन् इत्यादिरूपेण यो रेतसि तिष्ठन् इति जीवस्य इव सर्वावस्थासु अवस्थितत्ववचनात् सर्वावस्थास्वपि एषः परमपुरुषः अपि जीववत् भवत्येव। जीवः अस्ति चेत् जीवान्तर्यामी परमपुरुषः अपि भवेदेव। यतोहि यदि न भवति तर्हि सर्वान्तर्यामित्वम् अपगच्छति। परमपुरुषः सर्वान्तर्यामी, एवञ्च जीवस्यापि अन्तर्यामी एव। जीवस्य अन्तर्यामी अपि भूत्वा जीवं सहैव उपादाय एतस्मिन् शरीरे प्रविशति। अत्र जीवः संकोचविकार नाम विभिन्न अवस्थादिकमपि प्राप्नोति। अन्तर्यामिरूपेण वर्तते इति चेत् अन्तर्यामी तत्र, तर्हि यस्य अन्तः वर्तते तस्य ये दोषाः ते दोषाः अपि अत्र भवेयुः एव। यथा वयम् एकस्मिन् गृहे भवामः, तद्गतदोषादयः अस्मदुपरि अपि आयान्त्येव। तद्गत दुर्गन्धादयो वा सुगन्धादयो वा सद्विचारो वा दुर्विचारो वा सर्वोपि अस्माकं सहैव भवत्येव तत्रैव।
अस्मास्वपि आक्रान्ताः भवन्ति ते दोषाः। एवम् अत्रापि सर्वावस्थास्वपि जीवस्य इव एषः परमपुरुषः अपि पृथिव्यामपि भवति, चक्षुषि अपि भवति, सर्वत्रापि भवति। एवं विज्ञानेऽपि भवति, जीवेऽपि भवति। जीवस्य विभिन्नाः अवस्थाः भवन्ति चेत् तत्रापि भवति। तत्र सर्वत्रापि सः मया सह मदन्तर्यामिरूपेण वर्तते इति जीवोऽपि न जानाति। या सः जानाति उत न जानाति, तथापि तु परमपुरुषः तस्मिन् अन्तर्यामिरूपेण तु भवत्येव। न भवति इत्येवं रूपेण यः विरोधं करोति तस्य अन्तः अपि सः अस्त्येव, भवत्येव। अत एव खलु ये परन्नास्तिकादयः परमपुरुषं निन्दन्तः, तर्जयन्तः, दूषयन्तो भवन्ति, तस्याप्यन्तर्यामिरूपेण परमपुरुषः भवत्येव। तदीयकर्मानुगुणं भगवत्तिरस्कारादिकं तद्वारा कारयति सः भगवान्। अतः तदीयकर्मानुगुणमेव तत् कारयति। अतः तत्र तु परमपुरुषः अपि अस्त्येव। यो रेतसि तिष्ठन् इति सर्वावस्थास्वपि अवस्थितत्ववचनात् रेतसि तिष्ठन् इत्येवं रूपेण विशिष्टरूपेण तदपि वाक्यम् उपादाय उक्तम्। रेतोवस्था इत्येवं रूपेण पञ्चमावाहुतौ आपः पुरुषवचसो भवति इति पञ्चाग्निविद्यायाम् उक्तरीत्या ओषधिवनस्पतिरूपेण भवति, रेतोरूपेण भवति। तत्रापि अन्तर्यामिरूपेण परमपुरुषः भवत्येव। अस्ति इति रेतः न जानाति। गर्भे अपि भवति, गर्भे वर्तते इति गर्भः न जानाति, तत्पिण्डं न जानाति, तथापि तत्र भवत्येव अन्तर्यामिरूपेण। अन्यथा जीवानुप्रवेशोपि तत्र न भवति। अभवत् चेत् सः तत्र वर्तते एव इत्यर्थः। तद्विनापि परमपुरुषस्य विभुत्वेन रूपेण सर्वत्र व्याप्य विद्यमानत्वेन रूपेण अवस्थानं तु अस्त्येव। तद्विभुरूपेण अवस्थानं, तद्विना नियमनकर्तृत्वेन रूपेणापि अवस्थानं परमपुरुषस्य भवति इति स्पष्टरूपेण उपपादितत्वात् तद्गताः दोषाः एतस्मिन् भवेयुः एव। एतत् छन्दतोऽपि पठन्तु। पूयशोणितादि मज्जनम् अपुरुषार्थ एव इति सर्वे दोषाः। पूयशोणितादि मज्जनं नाम रेतसि भवति, गर्भे भवति। तत्र सर्वत्रापि शोणितादिषु एव खलु मज्जनं तस्य। शोणितादिकं तत्र भवत्येव शरीरे। रसादिकं भवति, रक्तादिकं भवति, रसादिकं भवति। एवञ्च तत्र सर्वत्रापि मज्जनमिति चेत् तत्र पूर्णरूपेण अवस्थानम् इत्यर्थः। यथा अवभृतस्नानं भवति, जले मज्जनं भवति, तद्वत् एतेषु दोषेषु अवस्थानं परमपुरुषस्य इति तस्य दोषसम्बन्धः एव, अपुरुषार्थः एव इति सर्वे दोषाः एतस्मिन्नपि परमपुरुषे भवन्त्येव। अतः जीवेन सह विद्यमानत्वात्, जीवे अन्तर्यामिरूपेणापि विद्यमानत्वात्, सर्वावस्थास्वपि विद्यमानत्वात् तद्गतदोषाणां सम्भवः परमपुरुषे भवत्येव। तदन्तर्यामिणः परस्य ब्रह्मणोऽपि ते दोषाः सम्भवन्त्येव इत्येवं रूपेण प्रबले पूर्वपक्षे प्राप्ते उच्यते। न भवन्ति एते दोषाः इति सिद्धान्तिनः उपपादयन्ति। न स्थानतोऽपि न तत्तत् स्थानेषु जीवे अन्तर्यामिरूपेण परमपुरुषः जाग्रदाद्यवस्थासु अन्यान्य अवस्थास्वपि रेतः, ओषधिवनस्पतयः, गर्भः पिण्डम् इत्यादि अवस्थास्वपि तत्तत् स्थानतः अपि दोषाः परस्य न भवन्ति। किमर्थं चेत् तदानीमपि तत् परं ब्रह्म नाम परमपुरुषः, सर्वान्तर्यामी परमपुरुषः
उभयलिङ्गमेव सर्वत्र उभयलिङ्गमेव हि यतः सर्वत्र तत् परं ब्रह्म उभयलिङ्गमेव अतः स्थानतोऽपि दोषाः न भवन्ति। तत् कथमुच्यते? श्रुतिरेव वक्ति तत् उभयलिङ्गमिति। अपहरपाप्मा विजरो विमृत्युर्विशोको विजिगत्सो पिपासो सत्यकामः सत्यसङ्कल्पः इत्यादिरूपेण तस्मिन् पाप्मसम्बन्धः एव नास्ति। निरवद्यं निरञ्जनम् अवद्यं नास्ति। अञ्जनं दोषः। निर्गतम् अञ्जनं यस्मात् तत् निरञ्जनं परं ब्रह्म। सत्यकामः सत्यसङ्कल्पः केवलं दोषाः न सन्ति इत्येव न वक्ति। गुणाः वर्तन्ते। सर्वमङ्गलविग्रहः कामाः सत्याः सङ्कल्पाः सत्याः। सत्यसङ्कल्पत्वं गुणः सत्यकामत्वं गुणः सर्वज्ञत्वं गुणः सर्ववित्वं गुणः। सर्वज्ञत्वम् आगतं चेत् तदन्ये सर्वेपि कल्याणगुणाः तस्मिन् भवन्त्येव। सर्ववेतृत्वं गुणः। यः सर्वज्ञः सर्ववित् यो माम् अजम् अनादिञ्च यो वेत्ति लोकमहेश्वरं। यः मां लोकमहेश्वरमिति वेत्ति लोकस्यैव सर्वस्यैव ईशानं वेत्ति। सर्वेशितृत्वं सर्वेश्वरत्वं परमपुरुषस्य गुणः। अजत्वं गुणः अनादित्वं गुणः। एते सर्वेपि कल्याणगुणाः। एकत्र दोषः नास्ति दोषसम्बन्धोऽपि नास्ति इति वक्ति। अपरत्र सर्वेपि कल्याणगुणाः तस्मिन् परमपुरुषे भवन्ति इत्येवं रूपेण उपपादयति। तर्हि जीवेन सह जीवगत अवस्थादिना ये दोषाः जीवे भवन्ति इत्येवं रूपेण वदामः ते दोषाः एतस्मिन् कथं भवेयुः? यदि भवेयुः तर्हि एते गुणाः अपि न भवेयुः। एवञ्च हेयप्रत्यनीकत्वम् अपहरपाप्मत्वं निरञ्जनत्वं निरवध्यत्वं तर्हि परमपुरुषे न स्यात्। अतः स्पष्टरूपेण परमपुरुषे एतत् लिङ्गद्वयं श्रुतौ एव अभिहितम्। परः पराणां सकलानयत्र क्लेशादयः सन्ति परावरेशे। यत्र क्लेशादयः परावरेशे न सन्ति स एव पराणां परः। ये लोके पररूपेण वर्तन्ते श्रेष्ठरूपेण वर्तन्ते ज्येष्ठरूपेण वर्तन्ते तेषां सर्वेषाम् अपेक्षयापि स एव परो भवति यस्मिन् दोषाः न भवन्ति। दोषाः भवन्ति चेत् सः परः एव न भवितुमर्हति। तर्हि पराणां परः कथं स्यात्? अतः दोष नाम अल्पदोषविशिष्टत्वात् लोके बहवः पराः भवन्ति श्रेष्ठाः भवन्ति। गुरुः आचार्यः इत्यादयः सर्वेपि देवाः। परन्तु राजानः भूपतयः चक्रवर्तिनः एवं ऋषयः एते सर्वेपि पराः। कुतः? अल्पदोषविशिष्टत्वात्। तेषां पराणाञ्च सर्वेषामपेक्षयापि अयं परः इति चेत् दोषसम्बन्धः एव न स्यात्। यत्र क्लेशादयः न सन्ति कुत्र? परावरेशे। पराणाम् अवराणाञ्च सर्वेषामपि योऽयम् ईशः तस्मिन्नेव एतत् सम्भवति। अतः स एव पराणां परः भवति इत्यादि श्रुतिस्मृतिभ्यां श्रुतिवाक्यं स्मृतिवाक्यम् उभयमपि एतदेव उपपादयति। स एव परमपुरुषः इत्येवं रूपेण नाम हेयप्रत्यनीकः परमपुरुष अखिलहेयप्रत्यनीकः समस्तकल्याणगुणाकरः एव परमपुरुषः परमात्मा सर्वेश्वरः सः अन्तर्यामी इति चेत् तत्कृते अन्तर्याम्याधारेण तत्सम्बन्धेन तद्गताः दोषाः अपि नैव स्पृष्टाः भवेयुः। अतः वदति निरस्त निखिलदोषगन्धताः
सार्वज्ञत्व सत्यसंकल्पत्वादि निरस्त निखिल दोषगंधता दोषाणां निरसनं न दोषगन्धस्यापि निरसनं तत्सम्बन्धोऽपि नास्ति एवं रूपेण विद्यमानः निरस्तनिखिलदोषगन्धः निरस्तनिखिलदोषगन्धता तस्य गुणः नाम हेयप्रत्यनीकता तस्य धर्मः तस्य लिङ्गं तस्य हेतुः चिह्नम् इत्यर्थः लिङ्गम् इति चेत् तस्य चिह्नम् एवं सार्वज्ञत्वं सत्यसंकल्पत्वं सार्वज्ञत्व सत्यसंकल्पत्वादि कल्याणगुणाः तादृशगुणवैशिष्ट्यं तदपि तस्य लिङ्गं हेतुः चिह्नम् इत्यर्थः तदुभयलक्षणं तत् चिह्नं नाम लक्षणं तदुभयलक्षणस्य लक्षणस्वरूप अवगतेः तदुभयलक्षणमेव तस्य परमपुरुषस्य स्वरूपम् इत्येवं रूपेण स्पष्टरूपेण अवगतेः ज्ञानात् इत्यर्थः ज्ञानात् परस्य ब्रह्मणः सर्वत्र अन्तर्यामितया अवस्थितस्यापि सर्वत्र परमपुरुषः यद्यपि अन्तर्यामिरूपेण अवस्थितः तथापि तदन्तर्यामीकृत दोषः नाम अन्तर्यामित्वमभूत् यस्य अन्तः अभवत् तद्गताः दोषाः येनं न स्पृशन्ति इत्यर्थः न दोषगन्धः सम्भवति अपितु सर्वनियामकरूप लीलारस एव तत्र दोषगन्धः अपि न भवति प्रत्युत सः तत्र नियमनं करोति लीलया आनन्देन तत्र उषित्वा दोषभूयिष्ठेऽपि स्थले उषित्वा तेषां नियमनं करोति यथा एकः साधुपुरुषः सत्पुरुषः उत्तमः ज्ञानी लोकं प्रविश्य आगच्छति ग्रामादिकं प्रविशति केवलं तावदेव चत्वरस्थानादिकं प्रविशति तद्गतानां दोषाणां सम्बन्धः तस्मिन् न भवति सः यथा वर्तते तथैव भवति न केवलं तावदेव तदीयप्रभावेण तदुपस्थित्या तत्सम्बन्धेन तत्र विद्यमानाः अपि केचन परिवर्तिताः भवन्ति अल्पदोषविशिष्टाः भवन्ति स्वस्मिन् विद्यमानान् दोषान् परित्यजन्ति एवं रूपेण तत्प्रभावेण यथा भवति तथा परमपुरुषस्य सम्बन्धेन तद्गताः दोषाः परमपुरुषं न लिप्तं भवति प्रत्युत तस्य दोषभूयिष्ठस्य तस्य नियमनं नियन्त्रणं तदपि लीलया नाम एषोऽपि परमपुरुषस्य एकः लीलाविशेषः क्रीडाविशेषः इत्येवं रूपेण वैभवविशेषः इत्येवं रूपेण अस्मत्कृते अवगतं भवति अतः सर्वनियमनरूप लीलारसः एव सः इत्यर्थः इति तदेव अत्र सूत्रे उपपादितं न स्थानतोऽपि स्थानसम्बन्धेनापि तस्य दोषसम्बन्धः न भवति पृथिव्यात्मादिषु पृथिव्याम् आत्मनि विज्ञाने रेतसि एवं अन्यत्र यत्र क्वापि अन्तर्यामितया अवस्थितस्यापि परस्य ब्रह्मणः जीवस्य तत्र तत्र अवस्थितस्य ये दोषाः उक्ताः जीवः अस्मिन् जगतीतले समायाति तत्र तत्र भवति परन्तु तत्र तद्गताः दोषाः तस्मिन् भवन्ति परन्तु ते दोषाः परमपुरुषे न भवन्ति न सम्भवन्ति कुतः उभयलिङ्गं सर्वत्र हि सर्वत्रैव परं ब्रह्म इदम् उभयलिङ्गं नाम जीवे विज्ञाने पृथिव्याम् अप्सु रेतसि एवम् अन्यत्र गर्भे पिण्डे घटपटादिषु सर्वत्रापि अन्तर्यामितया भवति चेदपि तन्नियमनार्थं तत्र तत् स्वकीय असाधारणलक्षणविशिष्टमेव भवति तद्धि उभयलिङ्गत्वरूपलक्षणम् इत्यर्थः इति सर्वत्र हि इति हेतौ यतः सर्वत्र
ಶ್ರುತಿಸ್ಮೃತಿಷು ನಿರಸ್ತನಿಖಿಲದೋಷತ್ವ ಸಮಸ್ತಕಲ್ಯಾಣಗುಣಾತ್ಮಕತ್ವ ಗುಣಾತ್ಮಕತ್ವರೂಪ ಉಭಯಲಿಂಗಂ ಉಭಯಲಕ್ಷಣಂ ಪರಂ ಬ್ರಹ್ಮ ಇತಿ ಅವಗತಂ. ಉಭಯಲಿಂಗಂ ಸರ್ವತ್ರ ಹಿ ಯತಃ ಸರ್ವತ್ರ ಶ್ರುತಿಷು ಸ್ಮೃತಿಷು ಸರ್ವತ್ರಾಪಿ ಉಭಯಲಿಂಗಂ ಇತ್ಯೇವಂ ರೂಪೇಣೈವ ತತ್ ಪರಂ ಬ್ರಹ್ಮ ನಿರ್ದಿಷ್ಟಂ ವರ್ತತೆ, ಜ್ಞಾಯಮಾನಂ ವರ್ತತೆ, ಅವಗಮ್ಯಮಾನಂ ವರ್ತತೆ ಇತ್ಯರ್ಥಃ ಇತಿ. ಭೇದಾದಿತಿ ಚೇತ್ ನ ಪ್ರತ್ಯೇಕಮತದ್ವಚನಾತ್ ಯಥಾ ಜೀವಸ್ಯ ಸ್ವತಃ ಅಪಹತಪಾತ್ಮತ್ವಾದಿಗುಣಕಸ್ಯಾಪಿ ದೇವಾದಿಶರೀರಸಂಬಂಧಿತಯಾ ಅವಸ್ಥಾಭೇದಾತ್ ಉಕ್ತದೋಷಸಂಬಂಧಿತ್ವಂ. ವಯಂ ಜಾनीमः जीवः अस्ति, यथा जीवः यथा परमपुरुषः समस्तकल्याणगुणाकरः सत्यसङ्कल्पत्वादिविशिष्टः गुणाष्टकविशिष्टः तथा जीवोऽपि स्वप्रकाशः एव अयमपि, परन्तु स्वकीयप्रारब्धकर्मसम्बन्धात् प्रकृतिसम्बन्धादिना तत् सर्वज्ञत्वादिकम् आच्छन्नं भवति, आच्छादितं भवति. अतः सः एवं रूपेण न प्राप्नोति. तथा यथा जीवस्य कृते एवं भवति तथा परमपुरुषस्य कृते अपि एवं भवति इति किमर्थं न स्यात्? दोषसम्बन्धः भवतु कामं जीवस्यैव, अपहतपात्मत्वादिगुणकस्यापि देवादिशरीरसम्बन्धितया, देवादिशरीरसम्बन्धं चेत् प्रकृतिसम्बन्धः, सम्बन्धितया अवस्थाभेदात् उक्तदोषाः भवन्ति. नाम शरीरगताः दोषाः जीवेऽपि भवन्ति. एवञ्च पृथिवी आपः तेजः इत्यादि भिन्नभिन्नरूपेण स्थानेषु, एवञ्च अवस्थाविशेषेष्वपि रेतसि पिण्डे सर्वत्रापि विद्यमानानां दोषाणां सम्बन्धः यथा जीवे तथा परमपुरुषे अपि भवतु कामम्. उक्तदोषसम्बन्धित्वम् एवं परस्यापि भवतु. किमर्थमिति चेत् यस्य पृथिवीशरीरमित्युक्तं देवः शरीरम्, अतः देवशरीरे प्रविशति जीवः, अतः देवगताः दोषाः गुणाः तस्मिन् भवन्ति. मनुष्यः शरीरं पाञ्चभौतिकः देहः, अतः तद्गताः दोषाः एतस्मिन् भवति. तिर्यक् शरीरं, जन्तुशरीरं, कृमिकीटादिशरीरं तदेव खलु. एवं पृथिवी शरीररूपेण अभूत्, आपः शरीररूपेण अभूत्, रेतः शरीररूपेण अभूत्, पिण्डं शरीररूपेण अभूत्, गर्भः शरीररूपेण अभूत्. तर्हि तद्गतदोषाः अपि यथा जीवे तथा एतस्मिन्नपि भवतु कामः. शरीरसम्बन्धात् दोषः, शरीरसम्बन्धे अपगते तस्मिन्नपि दोषो नास्ति इत्येव भवतु कामम्. यस्य पृथिवीशरीरम् इत्यादि शरीरसम्बन्धित्व अवस्थाभेदात् ते दोषाः तस्मिन्नपि स्युः इति चेत् न प्रत्येकमतद्वचनात्, प्रत्येकं प्रतिपर्यायम् अतद्वचनात् दोष असम्बन्धित्ववचनात्, प्रत्येकमतद्वचनात् प्रत्येकं प्रतिपर्यायं दोष असम्बन्धित्ववचनात्. तस्मिन्नेव पश्यन्तु, यः पृथिव्यां तिष्ठन् पृथिव्याः अन्तरः यं पृथिवी न वेद यस्य पृथिवी शरीरं स ते आत्मा अन्तर्यामी अमृतः इत्येवं रूपेण प्रतिपर्यायमपि तस्य सम्बन्धो वर्तते, तस्मिन् भवति, परन्तु सः एनं तत्र वर्तते इति न जानाति. सः एव तवापि अन्तर्यामी. सः कः इति चेत् अमृतशब्दवाच्यः इति प्रतिपर्यायमपि तस्मिन् दोष असम्बन्धित्वम् उच्यते. यदि दोषसम्बन्धः स्यात् तर्हि प्रतिपर्यायमपि तत्र दोष असम्बन्धित्वं न उच्येत. सते आत्मान्तर्याम्यमृतः अमृतः इत्यादिरूपेण. तदपि कथं माध्यन्दिनशाखायां षोडशवाक्येषु एवञ्च काण्वशाखायां षोडशवाक्येषु इति 32 परमपुरुषे दोष असम्बन्धित्ववचनमुच्यते.
अतः अनेन स्पष्टं भवति एतस्मिन् तत् दोषसम्बन्धः नास्ति इति। किंच सः अंतर्यामिरूपेण वर्तते इति सः न जानाति। कः? पृथिवी न जानाति, आपः न जानाति, रेतः न जानाति इति तस्मिन् अज्ञानमपि उच्यते, दोषसम्बन्धः अपि उच्यते, प्रतिपर्यायम् उच्यते। यत् दोष असम्बन्धित्ववचनात् यस्य पृथिवी शरीरम् इत्यादिषु येष ते आत्मा अंतर्याम्यमृतः इति अंतर्यामिणो हि निर्दोषत्वमुच्यते। येष ते आत्मा, स एव ते आत्मा, स एव अंतर्यामी तवापि, सः अमृतशब्दवाच्यः इति तस्मिन् नाम तस्य यः अंतर्यामी स एव तवापि अंतर्यामी, सः अमृतशब्दवाच्यः। निर्दुष्टः सः तव अंतर्यामी इत्येवं रूपेणैव उपपादयति श्रुतिः। वारं वारं तदपि इति अंतर्यामिणो हि निर्दोषत्वम् उच्यते। तत्र प्रत्येकमस्ति अतद्वचनात्, नाम दोष अभाववचनात्। तत् न इति वदति, अतत् न तत् अतत्, नाम दोषाभावत्ववचनादित्यर्थः। जीवस्य पराभिध्यानात् तत्स्वरूपं तिरोहितमित्युक्तम्। जीवस्य पराभिध्यानात् तत्स्वरूपं तिरोहितम्। तदीयं स्वरूपं तु इदानीं तत्र तिरोहितम् इत्यर्थः। अतः शरीरसम्बन्धित्वेपि परस्य एते न दोषाः। अतः शरीरसम्बन्धः अस्ति इति कृत्वा तस्य कृते एते दोषाः भवन्ति इति वक्तुं न शक्यते। यद्यपि जीवादयः एतस्यापि शरीरमेव, तथापि ते दोषाः एतस्मिन् कथमपि न भवति। अतः परमपुरुषः पूर्णरूपेण हेयसम्बन्ध हेयगन्धरहितः अपि इत्यर्थः इति। निरस्तनिखिलदोषगन्धः। अपि चैवमेके अपि च यदिदं जीवपरयोः एकस्मिन् शरीरे शरीरित्वेन अवस्थितयोः दोषसम्बन्धित्वं तद्विपरीतत्वं च उक्तम्। एवं एके शाखिनः स्वशब्देन अभिधीयते। द्वासुपर्णा सयुजा सखाया समानं वृक्षम् इत्यादि। जीवपरयोः एकस्मिन् शरीरे अवस्थितयोः, एकस्मिन्नेव शरीरे तयोः द्वयोः अपि अवस्थानम्। अपि च एतद्विनापि अन्यत्र श्रुतौ एके शाखिनः एवं वदन्ति, उभौ भवतः, परन्तु एकः तद्गत कर्मसम्बद्ध दोषान् भुङ्क्ते, अपरः तत्रैव अभिचाकशीति अत्यन्तं विशिष्टप्रकाशेण काशते। काश्रुदीप्तौ इति धातुः, काशते, तत्र चकासते इति रूपम्, अतिशयेन प्रकाशते इत्यर्थः। तदपि चाकशीति इत्येवं रूपेण णिचि प्रयोगः, अतिशयेन यङ् प्रयोगः, अतिशयेन काशते इत्यर्थः। तदपि अभि इति उपसर्गः, अभीतः चाकशीति, अभिचाकशीति। सः सर्वप्रकारेणापि तेन सहैव एकस्मिन्नेव वृक्षरूपे एतस्मिन् शरीरे भवति चेदपि प्रकाशमानः, जाज्वल्येन प्रकाशमानः एव भवति इत्यर्थः। सः कर्मफलस्य ईषदपि भोगं न करोति, ईषदपि कर्मफलस्य भोगं न करोति, अनश्नन् इति। ಇಪ್ಪವೆಯಾ ಅನಶ್ನನ್ನನ್ಯೋ ಅಭಿಚಾಕಶೀತಿ. ಸ್ಪಷ್ಟಂ ವಾಕ್ಯಂ.
दोषसम्बन्धित्वं तद्विपरीतत्वं च उक्तम् एके शाखिनः स्वशब्देन अभिधीयते तयोरन्यः पिप्पलं स्वादु अत्ति अनश्नन्न्यो अभिजाकशीति शरीरेषु शरीरत्वमेव जीवस्य नामरूपभाक्त्वेन कर्मवश्यता हेतुः नामरूपभाक्त्वं भवति शरीरसम्बन्धेन जीवः एतन्नाम्ना भवति एतद्रूपेण भवति अन्यथा तत्कृते अपि रूपं नास्ति तत् परस्यापि अविशिष्टमिति चेत् तदग्रे वक्ति कथं परस्य ब्रह्मणः अकर्मवश्यत्वेन कर्मफल अनशनमुच्यते कर्मफल अनशनं परमपुरुषस्य परस्य ब्रह्मणः कथमुच्यते चेत् अरूपवदेव हि इत्यादि अग्रिमं सूत्रं तदग्रे आलोकयामः।